ओम केशवाय नमः। मंगलम भगवान विष्णु मंगलम गरुणध्वज मंगलम पुंडरीकाक्ष मंगलाय तनु हरियाचम्या केशवाय नमः। नारायणाय नमः। माधवाय नमः। गोविंदाय नमो नमः। वृक्षाल्यः पवित्रो वा सर्वावस्थांगतो विवाय स्मरेत् पुंडरीकाक्षं सभायाभ्यन्तरः सुजी पुंडरीकाक्षपुनादो पुंडरीकाक्षपुनादो पुनाद पुंडरीकाक्षः। ओम पृथ्वी ज्वलन्तस्या मेरुविषे सुलञ्छन्दा कुर्मो देवतास्ने विनियोगः। पृथ्वी द्वयार्धा लोका देवी तुम विष्णार्धातञ्जदानमान् देवी पवित्रं कुरुजासनम् ऊर्ध्वकेशे विरूपाक्षे मां षोडशभोजने दिशि देवी शिखा मध्ये चामुण्डे चापराजिते दीक्षितमुक्तमहाकाया कल्पान्तनुपमान् भैरवाय नमस्तुभ्यमनुज्ञानदातु श्री श्रीमद्भैरवाय नमः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। ओम माद्यौः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि यतो यतः शमीयते ततो नो अवयं गुरुशन्नः गुरुप्रयाभ्यो भयन्नः पशुभ्यः शान्तिर्भवतु। श्रीमन्महागणाधिपतये नमः। लक्ष्मीनारायणाभ्यां नमः। वामहेश्वराभ्यां नमः। वाणीहिरण्यगर्भाभ्यां नमः। श्रीवृन्द्राभ्यां नमः। माता पितृचरणकमलेभ्यो नमः। इष्टदेवताभ्यो नमः। कुलदेवताभ्यो नमः। ग्रामदेवताभ्यो नमः। स्थानदेवताभ्यो नमः। वासुदेवताभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः। एतत्कर्मप्रधानदेवताभ्यो नमः। संकल्पः ओम विष्णुर्विष्णुर्विष्णुः श्रीमृतो महापुरुषस्य विष्णुराज्ञा प्रवर्तमानस्य श्रीब्रह्मणोन्नीतुतिपरार्धे विष्णुपदे श्रीश्वेतवाराहकल्पे वैवस्वतमन्तरे अष्टाविंशतितमे कलियुगे कलिप्रथम चरणे भूर्लोके भारतवर्षे जम्बूद्वीपे आर्यावर्तैकदेशान्तर्गतवाराणसी क्षेत्रे आनन्दवने महाशंशाने गौरीमुखे त्रिकण्ठकुराजिते वागिरित्याः विश्वेतीरे विक्रमसुखे बौद्धावतारे प्रभवारि श्रीजन्मत्राणां मध्ये रौद्रनाम्नि संवत्सरे श्रीसूरुत्तरायणे महामाङ्गल्यमासोत्तमे मासे पुनर्पवित्र शुद्धज्येष्ठमासे शुभे शुक्ले पक्षे अधिष्टम्यां वासरो वासरोस्तु अद्यवासरान्वितायाम् इन्दुवासरान्वितायाम् एवं ग्रहगुणगणविशेषविशिष्टायां समृतो गोत्रः वशिष्ठगोत्रस्य विनीतकुमार शर्मा अहं धर्मपत्नी मनीषा नाम्न्याः वरेशनामधेयस्य सरिता नाम्न्याः मम पितुः पुरुषोत्तम नामधेयस्य मम मातुः केशरबाई नाम्न्याः कुटुम्बस्य परिवारस्य अर्धगोत्रोत्पन्नस्य बालाजी शर्मा नामधेयस्य कुटुम्बस्य परिवारस्य दुर्सावार्षिकोत्पन्नस्य कुदिकोण्डा हेमन्तकुमार नामधेयस्य प्रियङ्का नाम्न्यां श्रीनाम्न्या ईशा नाम्न्या ललिता रवि नामधेयस्य कुटुम्बस्य परिवारस्य वनिकाला गोत्रोत्पन्नस्य रघुचर नामधेयस्य शशिकला नाम्न्याः श्रीवैष्णव नामधेयस्य मधुसूदन नामधेयस्य विष्णुरूपा नाम्न्याः प्रभावता नाम्न्याः कुटुम्बस्य परिवारस्य अर्धगोत्रोत्पन्नस्य ज्योतिर्गड्डस्य श्रीनिवास नामधेयस्य विजयदुर्गेश्वरी नाम्न्याः कुटुम्बस्य परिवारस्य अर्धगोत्रोत्पन्नस्य नागासाई अरविन्द नामधेयस्य वीरासुभाश्री नाम्न्याः जय सूर्यानंद नामधेयस्य कुटुम्बस्य परिवारस्य अर्धगोत्रोत्पन्नस्य लक्ष्मी सुंदरी नाम्न्याः कुटुम्बस्य परिवारस्य सौनकसागोत्पन्नस्य वीर साई नामधेयस्य चंद्र साई हरिणी नाम्न्याः कुटुम्बस्य परिवारस्य आत्मनः श्रुति स्मृति पुराणोक्तमनोरप्त्यार्थं कायिक भाषिक मानसिक सांसारिक ज्ञाता ज्ञाता चतुर्विध पुरुषार्थ द्वारा श्री परमेश्वर प्रीत्यर्थम कृपा प्रसाद लाभार्थम शरीरे उत्पन्नादिव्याधि जरा पीड़ा मृत्यु परिहार द्वारा प्राप्त लक्ष्मी प्राप्त्यर्थम प्राप्त लक्ष्म्याः दीर्घकाल संरक्षण पूर्वक सर्वत्र लाभ कीर्ति शत्रु पराजयार्थम आयु आरोग्य वृद्ध्यर्थम सकल कामना सिद्ध्यर्थम श्री काशी विश्वेश्वरनिमित्तमद्य दिने शाम सदा शिवलिंगोपरि यथामृतलब्धुचार द्रव्यैः पूजनाभिषेकं करिष्ये तत्रादौ निरुक्तादिध्यर्थं महागणपति स्मरणं च करिष्ये ओम महागणानान्त्वा गणपतिगो हवामहे प्रियानान्त्वा प्रियपतिगो हवामहे निधीनान्त्वा निधीगो हवामहे पुसोमा आहमजानिकृतमा तमजानिकृतं मा श्रीमन्महागणाधिपतये नमः। सर्वोपचारार्थे अनंत अनंत कोटि नमस्कारान् समर्पयामि नमस्करोमि न्यासः। ओम नमो गुदे रुद्राय हृदयाय नमः। नमो गुदे रुद्राय सर्षे स्वाहा। नमो गुदे रुद्राय शिखाय विडा। ओम नमो गुदे रुद्राय कवचाय। ओम नमो गुदे रुद्राय निरताय विडा। ओम नमो गुदे रुद्राय अस्त्राय पट गंगा तरंग रमणीयताकलापं गौरी निरन्तरयूषितवां वागं नारायण प्रियमनं वदापहारं वाराणसी पूर्वतिं भज विश्वनाथं नमः पार्वतीपतये हर हर महादेव। ओम नमस्ते उदमन्यौदोदैकवे नमः भाव्यामुदते नमः जाते शिवादनूरघोरा प्रकाशिनी दयानस्तन्व
वाशन्तमया गिरिजन्ता विशाखशीः जामि गुङ्गिरिजन्तास्ते विवृगतवे शिवाङ्गिरदाङ्कुरुमाहि घोषेः पुरुगं जगदा शिवेन पचषात्वा गिरिशाच्छा वदामसि यथानः सर्वामिज्जगदशमघोषमनाशताधियभोजतदिवक्ता प्रथमो दैव्यो विगगायुर्वाण्यं भयन्तर्वाशयासु धान्योदरातिः पराशुभा असौजस्ताम्रो वरुणगुरुघोषमङ्गलः जे जैनगोरुद्रा अवितो जिगृताः सहस्रशो वैकार्गोहेडयीमहे असौजो वज्रवती नीलग्रीवो बिलोहितः उदैनङ्गोपा अजरन्नजरन्नुदाहर्यः सरितो मृडयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुघे अथो जेष्यसवानो वन्तेभ्यो वरन्नमः प्रमुञ्चदन्वनुस्वयोराज्ञोर्जाम्माजाशभे सैकवः परातावगवो पपाव्यन्धनो गपदिनो विशल्यो बाणवाहुदाने सन्निशजायि गवाविशनिगङ्गतिः जातेः तिर्मीरिषमस्ते बभूपदे धनुः दयास्मान् विश्वादुस्वमैक्मया परिभुजा परिदेदन्वनो हेतिष्मान् प्रणक्तु विश्वतः अथो जयकुतुसवारेष्मन्निधेहिताम्मा आवातुर्यष्टवघोषासराक्षसते कुते निशीर्षल्यानामुगा शिवो नः शमनाववा नमस्तायुधाया नाततायुष्णवे ओवाभ्यामुतते नमो पाव्यान्तव धन्वने मानो महन्तमुतमानोर्भगं मानौक्षन्तमुतमानौक्षिताम्मा मानो पदेः पितरं मोदमातरं मानः प्रियास्तनूर्धरीरिघा मानस्तोकेतनये मानायुषिमानो गोकुमानोश्वे गुरीरिघा मानोभ्येरानुदभामिनो पदेरघुमन्तः सतस्वाहवामहे नमो हिरण्यवाहवे शेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः शिक्विञ्जराय सुगीमते पथीनां पतये नमो नमो हरिकेशायो पवितिने पृष्ठानां पतये नमो नमो पवृषाय व्याधिने नानां पतये नमो नमो भविष्यति जगतां पतये नमो नमो रुद्राय ददायिने क्षेत्राणां पतये नमो नमः सूतायां देवनानां पतये नमो नमो रोहितास्तपतये वृक्षाणां पतये नमो नमो भुवन्तये पाणिविकृताय उभदीनां पतये नमो नमो मन्त्रिणे पाणियाक्षाणां पतये नमो नमः चिर्घोघाय ग्रन्थयते पतीनां पतये नमो नमः कृष्णाय दयाधावते सुनां पतये नमो नमः रामानाय दिव्या दीनाभ्यादिनीनां पतये नमो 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 निचेरवे परिचरायारण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निखङ्गिणैकुदिवते तस्कराणां पतये नमो नमः ऋगाभ्यो दीघाकुभ्यो षतां पतये नमो नमो शिवभ्यो नकञ्चर्भ्यो कृन्तानां पतये नमः नमस्नेगणे गिरिजराय गुणुञ्जानां पतये नमो नमैकुभ्यो धन्वा विषभो नमो नमः आधन्वानेभ्यः प्रतिदधाने विषभो नमो नमः शिल्यो विषभो नमो नमो विश्रेभ्यो विषभो नमो नमः सौभ्यो जागृषभो नमो नमः दयानेभ्यः सीने विषभो नमो नामस्तभ्यो दाविषभो नमो नमः सभाभ्यः सभापति विषभो नमो नमो शेभ्यो शब्दविषभो नमो नमः आभ्यादिनीभ्यो विद्यन्ते विषभो नमः अरण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमः निखङ्गिण इकुदिमते तस्कराणां पतये नमो नमः ऋगाभ्यो दिघाकुभ्यो षतां पतये नमो नमो शिवभ्यो नकञ्चर्भ्यो कृन्तानां पतये नमः नमस्नेगिणे गिरिजराय गुणुञ्चानां पतये नमो नमैकुभ्यो धन्वा विषभो नमो नम आतन्वानेभ्यः प्रतिदाने विषभो नमो नमः आशिभ्यो विषभो नमो नमो विश्वेभ्यो विषभो नमो नमः स्वभ्यो जागृषभो नमो नमः दयानेभ्यः सीने विषभो नमो नामस्तिभ्यो विषभो नमो नमः सभाभ्यः सभाविषभो नमो नमो शेभ्यो विषभो नमो नमः आभ्यादिनेभ्यो विद्यन्ते विषभो नमो नमः गणार्तिगोदे विषभो नमो नमो गणेभ्यो गणपतिविषभो नमो नमो व्रातेभ्यो व्रातपतिविषभो नमो नमो वृषेभ्यो वृषपतिविषभो नमो नमो विरूपेभ्यो स्वरूपे विषभो नमो नमः सेनाभ्यः सेनानिविषभो नमो नमो रथिभ्यो अरथे विषभो नमो नमः दुर्यः सङ्ग्रहीति विषभो नमो नमो महाभ्योरुके विषभो नमः नाम सचिवोरधिकारे विषभो नमो नमः कुलालेभ्यः कर्मारे विषभो नमो नमो निखादेभ्यः पुञ्जिष्टे विषभो नमो नमः शनिभ्यो विषभो नमो नमः दिव्यः विषभो नमो नमो भवाय जरुदाय नमः कपदिने दुगेशाय नमः सहस्राक्षाय सन्मने च नमो गिरिजयाय विटाय च नमो मीरिषमाय देगुमते च नमो शिवाय च पावनाय च नमो बृहते च वर्गीयसे च नमो वृद्धाय वृद्धे च नमो ग्राय वृथमाय च नमः शवेजाजिराय च नमः
शीघ्राय शिभ्याय च नमो ऊर्म्याय शिवन्याय च नमो नादेयाय द्विप्याय च नमो ज्येष्ठाय कनिष्ठाय च नमः पूर्वजाय च परजाय च मध्यमाय च पगुलभाय च नमो जगन्याय च बुद्ध्याय च नमः सौभ्याय च प्रतिजाय च नमो जाम्याय क्षेम्याय च नमः लोक्याय च वशन्याय च रोर्याय च खल्याय च नमो वन्याय क्षियाय च नमः श्रवाय च प्रसवाय च नमः शिखेणाय च सुधाय च नमः दूराय च वेदिने च नमो बिल्मिने च कवचिने च नमो बर्मिने च पुरुधिने च नमः श्रुताय सुदेनाय च नमो दुन्द्वियाय च अनन्याय च नमो दृष्टवे च वृषाय च नमो निगङ्गणे च कुदिमते च नमः शिश्ने कवे च युधिने च नमः स्वायुधाय धन्वने च नमः धियाय धियाय च नमः काट्याय च नित्याय च नमः कुल्याय धर्याय च नमो नादेयाय वैशन्ताय च नमः गोप्याय च वट्याय च नमो वीर्याय च द्व्याय च नमो मेघ्याय च द्वितीयाय च नमो वर्ख्याय च नमो वात्याय च रेक्ष्म्याय च नमो वास्तव्याय च वास्तुवाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः संघभे च सुपदये च नमो गुराय च भीमाय च नमो ग्रेवधाय च दूरेवधाय च नमो हन्त्रे च नीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः जम्भवाय च मयुर्भवाय च नमः शंकराय च मष्कराय च नमः शिवाय च शिवतराय च नमः वाद्याय च नमः प्रतरणाय च उत्तरणाय च नमस्तीर्थ्याय च गुल्याय च नमः शिक्व्याय च भेन्याय च नमः सिगदियाय च राज्याय च नमः किग्गोशिलाय क्षणाय च नमः कपर्धिने च पुलस्तये च नमः हिरण्याय च पृथ्व्याय च नमो व्रियाय च गोष्ठ्याय च नमस्तल्प्याय च गेद्याय च नमो वेदव्याय च विवेक्याय च नमः काट्याय च गभरेष्ठाय च नमः सुख्याय च हर्त्याय च नमः पाकुसुभ्याय च ऋष्याय च नमो लोप्याय च वल्प्याय च नमः ऊर्व्याय च सूर्व्याय च नमः पर्णाय च पर्णशिदाय च ऋतुगमाणाय च विघ्नते च नमः गिरिते च विगिरिते च नमः ईकुग्भ्यो नमो नमो वः गिरिकेभ्यो देवानागुरुदेभ्यो नमो विष्णुमत्येभ्यो नमो विष्णुकेभ्यो नमः निरतेभ्याद्रापे अन्धस्वरे दर्तनील्लोहिताशां प्रजानां मेघां पशूनां माभिर्मारो मोचरः किञ्चनामोदायि मारुदाय तवसे कपर्दिने च वीराय पुरुहरामहे मतिः यथा श्यामसुधिपदे चतुपदे शुभङ्ग्रामे सुरनाथुरं मा जाते शिवातनुः शिवा विश्वाः वेगजी शिवा शिवेगजी दयानो मृडजीवसे परिणो रुद्रस्य हेतुर्वङ्कृतपद्वेखय धर्मधिकायोः अवधिरामग्रोगाय तनयाय वडामि दृशमदयो नः सुपना वा परमे वृक्षायुधन्निधाय कृतं वसानाचिर्विनागमृतागहि विकृतपिरोहित नमसे सुवाहास्ते गोहे जीवन्निस्वन्निवन्तुताः तदराणि भूस्तमयेतयः राजामीशानो गुवः पराजीनामुखाकृते अलङ्क्यातानि चेवादिभूम्यां मा रेखा गुरुयोजने वदन्वानि तन्मसि यस्मिन् मातेण्डवेन्दर्घ्यवादी रेखा गुरुयोजने वदन्वानि तन्सि नीलग्रीवाः द्विगण्ठादिगोरुदावृताः रेखा गुरुयोजने वदन्वानि तन्सि नीलग्रीवाः द्विगण्ठाः सर्वाधाक्षमादराः रेखा गुरुयोजने वदन्वानि तन्सि जय वृक्षे गुरुञ्जरा नीलग्रीवंसि जय भूतानामधिपतयो विजिघासा कर्तिनः रेखा गुरुयोजने वदन्वानि तन्सि जय पदाम्पतिरक्षैलपदावृता रेखा गुरुयोजने वदन्वानि तन्सि जय तीर्थानि प्रजलदिघासानि गङ्गणः रेखा गुरुयोजने वदन्वानि तन्सि जय नेगुनिवासे गुरुजनान्ना रेखा गुरुयोजने वदन्वानि तन्सि जय तावन्तशभूया घोषश्चातिसोर्धाभिदे रेखा गुरुयोजने वदन्वानि तन्सि नमो सुतेभ्यो जय दिवि जय काम्बनिगुवः तेभ्यो दुराच्य दशप्रतिचितो दिजितो स्वाहा देभ्यो नमो स्वेनो बन्धुसेनो प्रणयन्ते मोचनो दृढमेकाञ्जां वेदमः नमो स्वेभ्यो जयन्तर्घ्ये जय काम्बादैगुवः तेभ्यो दुराच्य दशप्रतिचितो दिजितो स्वाहा देभ्यो नमो स्वेनो बन्धुसेनो प्रणयन्ते मोचनो दृढमेकाञ्जां वेदमः नमो स्वेभ्यो जयवृत्यां जय कामन्नगुवः तेभ्यो दुराच्य दशप्रतिचितो दिजितो स्वाहा देभ्यो नमो स्वेनो बन्धुसेनो प्रणयन्ते मोचनो दृढमेकाञ्जां वेदमः ॐ भूं भुवः ॐ स्वाहा ॐ मातरं भगञ्जयामहे सुगन्धिं पुष्टिवर्धनां मारुवारुगोविवन्दनार्थोर्मुख्यमामृताथा त्र्यम्बकञ्जयामहे सुगन्धिं प्रतिवेदनां मारुवारुगोविवन्दनार्थो मुख्यमामुतः ॐ मा सिद्ध्यो जातमर्वद्यामि सिद्ध्यो जाताय वै नमो नमः मवे भवेनादिभूषमानुभूतवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनुन्मनाय नमः घोरेभ्यो घोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यो नमस्ते अस्तुरूपेभ्यः सर्वेशाय महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानां ईश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोधिपति ब्रह्मा शिवो मे अस्तु सदा शिवो महाशिवो नाम शिवदिसेविता नमस्ते अस्तु मामाहि घोषेहि निवर्तयाम्यायुगेनाध्याय प्रेरणाय राजभोगाय वृजस्वाय
सुविद्याया विश्वानि देव सवितद्धुरितानि पराशुवायुरन्तन्नाशुवाद्यौः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि सर्वे काम्बायिकभेदानाघोरशो यत्साम सर्वे गावैनामेतद्वेदानाघोरशेन विघिञ्चति अमृताभिषेकोऽस्तु शान्तिपुष्टिस्तुष्टिश्चास्तु नमः पार्वतीपतये हर हर महादेव। नमः शंभवाय च मयोद्भवाय च नमः शंकराय च मस्कराय च नमः शिवाय च शिवतराय च भगवते श्याम सदाशिवकाशी विश्वेशस्वरूपाय वसिष्ठेश्वर महादेवाय नमः। अभिषेकं समर्पयामि। रत्नैकल्पितमानसंयमजलैः स्नानं च देव्याम्बरम् नानारत्नविभूषितं मृगमदामोदाङ्कितं चन्दनं जाति चम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते हृत्कल्पितं गृह्यतां सौवर्णेन वरत्नखण्डरचिते पात्रे घृतं पायसम् भक्ष्यां पंचविधं पयोदधियुतं रम्भाफलं पानकं शाकानामयुतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलं ताम्बूलं मनसा मया विरचितं भक्त्या प्रभु स्वीकुरु छत्रं चामर्योर्युगं व्यजनकं चादर्शकं निर्मलं वीणा वेरिमृदङ्गकाहलकला गीतं च नृत्यं तथा साष्टाङ्गं प्रणुतुस्तुतिर्बहुविधा हेतत्समस्तं मया सङ्कल्पेन समर्पितं तव विभो पूजां गृहाण प्रभो आत्मा त्वं गिरिजामते सहचरा प्राणशरीरं गृणम् पूजा ते विषयोपभोगरचना निद्रा समाधिस्थिति संचारः पदयो प्रदक्षिणविधे स्तोत्राणि सर्वा गिरौ यद्यत् कर्म करोमि तद्वदखिलं शम्भो तवाराधनं करचकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा परार्थम् एतमवेतं वा सर्वमेतच्छमस्व। जय जय करुणाब्धे श्रीमहादेव शम्भो। पुरितमञ्जुषतमं देवभूतं माधुपाकयापयामि प्रत्यक्षदीपं दर्शयामि नाभ्या आशीदन्तर्षिकोशिष्णोद्योः समवर्तताभ्यामुद्राधृत्वा लोकामुकल्पयन्नादीन् मुद्रां प्रदर्शयां प्राणाय स्वां पानाय स्वां व्यानाय स्वां दानाय स्वां समानाय स्वां ब्रह्मणे नमः। मध्ये श्रावणोदर्शयामि पूर्णादे सुप्राते आचमनीयं जलं समर्पयामि। इदगो अभिः प्रजननं मे असुरवीरगो सर्वगणकुसुसये आत्मधन प्रजाजनि परिजनि लोकजन्यवयदनि अग्निः प्रजां बहुलां मे करोत्पन्नं पयोरेतो अस्मासु दत्ता कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। मंत्रपुष्पाञ्जलिः ओं जत्नेन यजन्त देवास्तानि धर्माणि प्रथमान्यासन्नाते अनागं महिमानः सजन्त तत्र पूर्वे साध्या सन्ति देवाः नानासुगन्धिपुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिर्मया दत्ता ग्रहाणः परमेश्वराय यानि कानि च पापानि जन्मान्तर्कृतानि जातानि सर्वाणि नश्यन्तु प्रदक्षिणां पदे पदे नमः सर्वेतार्थाय जगदाधारे तवे पञ्चाङ्गोऽयं प्रणामस्ते प्रयत्नेन मया कृता पञ्चाङ्गं वा प्रणमेत प्रार्थयेत मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वराय यत्पूजितं मया देव परिपूर्णं ततस्तु मे। सौराष्ट्रे सोमनाथं च श्रीशैल्ये मल्लिकार्जुनम् उज्जैन्यां महाकाला ओंकारमलेश्वरं बलल्यां वैद्यनाथं च डाकिन्यां भीमशङ्करं शेतुवन्दे तु रामेशं नागेशं दारुकावने वाराणस्यां तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं कुष्मे शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठेन नरः सप्तजन्मकृतं पापं स्मरणेन विनश्यति।
पापोऽहं पापकर्माहं पापात्मा पापसम्भवा त्राहि मां पार्वतीनाथ सर्वपापा सर्वकष्टा सर्वदुःखा हरो हरः अनेन यथा मिलितलब्धोपचारद्रव्यैः पूजनपूर्वकृत्राभिषेककर्मणः तेन श्रीशां सदाशिवः प्रियन्तान्नममा यस्य स्मृत्याजनामुक्त्यादौ पूजाक्रियादिषु न्यूनं सम्पूर्णतायाति सद्यो वन्दे तमचितम् ॐ विष्णवे नमः ओम विष्णवे नमः ओम विष्णवे नमः आशीर्वादः पुनस्त्वादित्या रुद्रापशवः सामेन्दातां पुनर्ब्रह्माणो वसुनीतयज्ञैः घृतेन तमन्तन्वं बद्धाय स्वास्त्याः सन्तु यजमानस्य कामाः आयुष्याभिवृद्धिरस्तु उत्तरोत्तरवृद्धिरस्तु चिन्तितमनोरथसिद्धिरस्तु श्रीकाशी विश्वेश्वरकृपाप्रसादसिद्धिरस्तु नमः पार्वतीपतये हर हर महादेव।